योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। ईदुदेद्वेतनं प्ररह्यं तस्याग्रे अधसोमात्। किं प्रचलति मूत्रमीत्वयोरसिद्धत्वात् अयावादेशप्रसङ्गः इति दोषं मनसि निधाय तस्य निराकरणार्थं यत्नः प्रचलति। तत्र किम् अयादयः न भवन्ति इति वक्तव्यम् इति प्रथमवार्तिकेन उक्तम्। अनन्तरं भाष्यकारेण योगारम्भसामर्थ्यात् वचनार्थो हि सिद्धे इति एवं स्वीकृत्य योगारम्भसामर्थ्यादेव प्रकृतिभावोऽपि भवति न हि एकं प्रयोजनं योगारम्भं प्रयोजयति इत्युक्तम्। ततः परञ्च वार्तिककारेण विप्रतिषेधाद्वा इति वार्तिकम् उल्लिखितम्। तस्य विप्रतिषेधाद्वा इति वार्तिकस्य एव विवरणम् इदानीं प्रचलदस्ति। विप्रतिषेधाद्वा इति वार्तिककारेण विप्रतिषेधे परङ्कार्यमिति सूत्रेण एव प्रगृह्य संज्ञा अयादीन् बाधित्वा प्रवर्तते इत्यर्थः प्रतिपादितः। एवं प्रतिपादनानन्तरं विप्रतिषेधेनैव भवति इत्युक्तेपि ततः परं पुनः प्रश्नः पृष्टः, अत्र विप्रतिषेध एव भवितुं नार्हति। कथं विप्रतिषेधो न भवति इति प्रश्ने द्वयोः कार्ययोः एकत्र प्राप्तिः विप्रतिषेधः, द्विकार्ययोगो हि विप्रतिषेधः। अत्र द्विकार्ययोगो नास्ति इत्युक्तम्। ततः परञ्च नास्ति, न हि केवलं द्विकार्ययोगः विप्रतिषेधः किं तर्हि असम्भवोऽपि इति रूपेण असम्भवमात्रं स्वीकृत्यापि विप्रतिषेधः वक्तुं शक्यते इति विचारः आरब्धः। एवञ्च असम्भवतां स्वीकृत्य यदि अयादयः भविष्यन्ति तर्हि प्रगृह्यसंज्ञायाः निमित्तं नावशिष्यते, यदि प्रगृह्यसंज्ञा प्रवर्तते तर्हि प्रकृतिभावो भवति इति कृत्वा अयादयः न भवन्ति इति एवं रूपेण विप्रतिषेधः असम्भवरूपः विप्रतिषेधः प्रकृते वर्तते। अतः विप्रतिषेधे परम् इत्यनेन कार्यकालपक्षमाश्रित्य परत्वात् प्रगृह्यसंज्ञा भविष्यति इति उत्तरम् उक्तम्। तस्मिन् उत्तरे उक्ते पुनरत्र विवरणम् आरभ्यते। विप्रतिषेधखण्डनार्थम् एवमपि अयुक्तः कः? एवमपि अयुक्तः विप्रतिषेधः। कुतः अयुक्तः? सतोर्हि विप्रतिषेधो भवति। यौ तत्र भवतः तयोर्मध्ये विप्रतिषेधो भवति। यथा गृहे कुत्रचित् बालकद्वयं वर्तते, तत्र मया एकं चाकलेहं दत्तं, तदानीं विप्रतिषेधः, मया खाद्यमिति। यदा तु एकः बालकः क्वचित् कार्यान्तरे गतः, अर्थात् तत्र न वर्तते, एक एव बालकः तत्र वर्तते चेत् मया एकस्मिन् चाकलेहे दत्ते न कोऽपि कस्यचित् विरोधः, स एव स्वीकरोति, यः अस्ति सः स्वीकरोति। तद्वदत्रापि यदि तौ द्वौ भवतः तर्हि विप्रतिषेधः भवितुमर्हति। अत्र नतौ स्तः इत्यस्य कः आशयः? एकस्मिन् काले उभवपि न भवितुमर्हतः इत्याशयः। एवमप्ययुक्तः सतोर्हि विप्रतिषेधो भवति। न च अत्र इत्वोत्वे स्तः नापि मकारः उभयमसिद्धम्। किमर्थं नास्ति भोः इत्युक्ते आदौ इत्येव अस्ति इति चिन्तयति एचोयवायावः इति सूत्रम्। अतः एचोयवायावः इति सूत्रदृष्ट्या अत्र मत्वम् ऊत्वं नैव अस्ति। किं वर्तते? एकारो वा इकारो वा ओकारो वा एचः एव तत्र वर्तन्ते। अतः एचोयवायावः इति सूत्रदृष्ट्या
न वा तत्र मकारः अस्ति न वा तत्र ऊकारः अस्ति। किमर्थम्? अदसोसेर्दादुदोमः इति सूत्रं त्रिपाद्यामस्ति, तद् न ज्ञायते। अतः मत्वं मीत्वं विधायकयोः मूत्वमीत्वयोः विधायकयोः सूत्रयोः त्रिपाद्यां वर्तमानत्वेन तस्य सूत्रस्य एचोयवायावः इति सूत्रदृष्ट्या अभावेन असिद्धत्वादभावेन किं चिन्त्यते? अत्र किमपि अन्यत् कार्यमेव नास्ति, एकः एव अस्ति कार्ययोगः एचोयवायावः इति, नान्यस्य कस्यचित् तत्र प्राप्तिः इति चिन्तयति एचोयवायावः। एवञ्च द्वयोः कार्ययोः प्राप्तिः अथवा असम्भवोऽपि कीदृशः? उभयोः तत्र प्राप्तिरस्ति चेदेव तदानीम् असम्भवः। अत्र ज्ञानमेव नास्ति एचोयवायावः इति सूत्रं प्रति इति कृत्वा अत्र विप्रतिषेध एव भवितुं नार्हति। सतोर्हि विप्रतिषेधो भवति न चत्र इत्वोत्वे स्तः नापि मकारः उभयमसिद्धम्। तर्हि ईत्वम् ऊत्वं मकारः एतत् सर्वं न ज्ञायते इति कृत्वा तद् न वर्तते। न वर्तते चेत् कथं विप्रतिषेधः वक्तुं शक्यते? अतः अत्र विप्रतिषेध एव नास्ति इति पूर्वपक्षिणा विप्रतिषेधाद्वा इति वार्तिकं खण्डितम्। तर्हि विप्रतिषेधाद्वा इति वार्तिकेन एचोयवायावः इत्येतद् बाधित्वा प्रगृह्य संज्ञा प्रवर्तते इति यद् वार्तिककारस्य मतं तन्मतम् अत्र खण्डितम्। अग्रे निरूपयति अस्य उत्तरत्वेन समाधानं वक्ष्यते। आश्रयात् सिद्धत्वं यथारोरुत्वे, एतद् वार्तिककारस्यैव वचनं। वार्तिककारः जानाति विप्रतिषेधाद्वा इति वार्तिकं लिखन् वार्तिककारः चिन्तयति विप्रतिषेधे परङ्कार्यमित्यनेन कार्यकालपक्षे परत्वात् प्रगृह्यसंज्ञा भवति प्रकृतिभावश्च सिद्ध्यति इति इष्टं सिद्धं भवति इति यदि अहं वदामि तर्हि कश्चन प्रश्नं प्रष्टुम् अर्हति। अत्र विप्रतिषेध एव भवितुं नार्हति इति रूपेण एवं प्रश्नं कश्चित् करोति इति विचिन्त्य वार्तिककारः साक्षात् उत्तरं लिखित्वा स्थापितवान्। किमुत्तरम्? आश्रयात् सिद्धत्वं यथारोरुत्वे इत्युत्तरम्। प्रश्नः कः पृष्टः? अत्र इत्वोत्वयोः असिद्धत्वात् विप्रतिषेधः भवितुं नार्हति इति पृष्टः। उत्तरं किं दीयते? इत्वोत्वयोः असिद्धत्वं नास्ति इति उत्तरं दीयमानम्। आश्रयात् सिद्धत्वम् असिद्धत्वं न सिद्धत्वं यथा यथा इति उदाहरणप्रदर्शनं रोरुत्वे आश्रयात् सिद्धत्वं भवति। आश्रयादित्युक्ते किञ्चिदुपादय्य किमपि कार्यं विधीयते। एवं चिन्तितः कश्चित् शिशुः इतोपि उदरे एव अस्ति, तर्हि शिशोः उदरे स्थितिं मनसि निधाय तदर्थं वस्त्रादिकं स्वीक्रियते। तदानीं यदि शिशुरस्तीत्येव ज्ञानं नास्ति तस्मात् प्राक् वस्त्रादिकं स्वीक्रियते वा? पत्नी गर्भिणी एव नास्ति तदानीं वस्त्रादिकं न स्वीक्रियते। तदर्थं वस्त्रस्वीकारः कदा आरभ्यते? सः अस्ति तत्र यदि ज्ञानं भवति चेत्। तर्हि यदि तत्र कार्यम् इदानीं वस्त्रक्रयणं सः इदानीं पिता गत्वा किञ्चित् शिशोः वस्त्रादिकं क्रेतुम् इच्छति इत्यस्य कः आशयः? अस्य पुत्रः वा पुत्री वा अग्रे भविता अस्ति इति अर्थः। एतदस्माभिः दृष्ट्वा एव अवगन्तव्यं नास्ति, पत्नी गर्भिणी वा न वा इति परीक्ष्य अवगन्तव्यं नास्ति। अयं वस्त्रादिकं स्वीकरोति इत्यस्यैव सः अर्थः, पत्नी एषा गर्भिणी। तद्वदत्र ईत्वम् ऊत्वञ्च अधशब्दस्य मकारपरकस्य उद्देशं कृत्वा किं क्रियते? प्रगृह्य संज्ञा विधीयते। मीत्वं मूत्वञ्च उद्दिश्य प्रगृह्य संज्ञा विधीयते।
तत्प्रगृह्यसंज्ञा विधानसामर्थ्यादेव किं भवति इत्वोत्वयोः सिद्धत्वं भवति, असिद्धत्वस्य नाशः भवति। तदेव लिख्यते आश्रयात् सिद्धत्वम् इत्यनेन। आश्रयात् सिद्धत्वं भविष्यति इति भाष्यकारस्य वाक्यम्। कथम् एवम् अन्यत्रापि अस्ति वा? आश्रयात् सिद्धत्वं भवति इति भवान् वदति, एवम् अन्यत्र कुत्रचित् अस्ति वा? यथारोरुत्वे अतोरोरप्लुतादप्लुते इति किञ्चित् सूत्रमस्ति। एतत् लघुसिद्धान्तकौमुद्यामप्यस्ति। किं करोति? एतत् अस्माभिः ईदूदे द्विवचनं प्ररह्यमित्यत्रापि पठितमेव। अप्लुतादप्लुते इत्यस्य विषये विचारकाले एतत् सूत्रं पठितम्। तर्हि अत्र किम्? अत्र अप्लुतादप्लुते इत्यस्य विषये नास्ति, अतोरोरप्लुतादप्लुते इत्यत्र रोहो इत्यस्य विषये अस्ति। कुत्र वर्तते अतोरोरप्लुतादप्लुते इति सूत्रं? षष्ठे अध्याये वर्तते। किं करोति? रोः स्थाने उकारादेशं करोति। रोः स्थाने उकारादेशं करोति। परन्तु रोः स्थाने उकारादेशः कर्तव्यश्चेत् पूर्वं तत्र रुः भवेत्। पूर्वं रु तत्र अस्ति चेत्, इदानीं सुधी उपास्य इत्यत्र ईकारः अस्ति चेदेव इको यणचि इत्यनेन ईकारस्य स्थाने यकारः कर्तुं शक्यते। तर्हि स्थानी तत्र अस्ति चेदेव तस्य कार्यं किमपि कर्तुं शक्यते। तद्वदत्र अतोरोरप्लुतादप्लुते इत्यनेन रोः स्थाने उकारः विधीयते। रोः स्थाने उकारः विधातव्यः चेत् तत्र पूर्वं रुः भवेत्। तर्हि रुः कथं भवति? ससजुषो रुः इति सूत्रेण भवति। रुः कथं भवति? ससजुषो रुः इति सूत्रेण भवति। पदान्तस्य सस्य सदुःशब्दस्य च रुः स्यात् इति खलु। तर्हि तेन रुः भवति। तद् रुविधायकं सूत्रं कुत्र वर्तते? अष्टमे अध्याये तृतीये पादे वा द्वितीये पादे वा वर्तते। तर्हि त्रिपाद्यां वर्तते। रुविधायकं सूत्रं ससजुषो रुः इति त्रिपाद्यां वर्तते। रोः स्थाने उकारादेशविधायकं सूत्रं सपादसप्ताध्याय्यां वर्तते। यदि त्रिपाद्या विधीयमानस्य रु इत्यादेशस्य एव असिद्धत्वं, तर्हि अतोरोरप्लुतादप्लुते इति सूत्रं कुत्र कार्यं कुर्यात्? कुत्रापि कार्यं कर्तुं न शक्नोति। यतोहि ससजुषो रुः इत्यनेन क्रियमाणः रुः असिद्धः चेत् कुत्रापि रु इति न उपलभ्यते। तर्हि रु इति नोपलभ्यते चेत् अतोरोरप्लुतादप्लुते इत्यनेन वा अथवा हसिच इत्यनेन वा उत्वं कर्तुं न शक्यते। यदि कर्तुं न शक्यते तर्हि सूत्रं किं करोति? किमपि न कर्तुं शक्नोति, व्यर्थं भवति। तदानीं किं वदामः? सूत्रस्य वैयर्थ्यं कदापि अङ्गीकर्तुं न शक्यं। सूत्रं व्यर्थमिति वक्तुं न शक्यते। सूत्रस्य किञ्चित् किमपि तु प्रयोजनं वक्तव्यं। तर्हि अत्र इदानीम् अतोरोरप्लुताद् एकमेव सूत्रं न, अतोरोरप्लुतादप्लुते हसिच अनन्तरं हलिसर्वे भो भगो अघो अपूर्वस्य योषि, एवं बहूनि सूत्राणि सन्ति। एतानि सर्वाणि कस्य स्थाने कार्यं कुर्वन्ति? रोः स्थाने कार्यं कुर्वन्ति। तर्हि एतेषां कृते रुः एव असिद्धः चेत् कथम् एते कार्यं कर्तुम् अर्हन्ति इति प्रश्नः उपलब्धः। तदानीमुच्यते अतोरोरप्लुतादप्लुते इति सूत्रे रोः इति उच्चारणसामर्थ्यात् रु इति उद्दिश्य कार्यविधानाज्ञापकात् किं भवति? रु अत्र सिद्धः भवति इति स्वीक्रियते। ससजुषो रुः इत्यनेन विधीयमानं ऋत्वकार्यम् अतोरोरप्लुतादप्लुते इति सूत्रस्य कृते सिद्धं भवति इत्यर्थः स्वीक्रियते। एतदेव आश्रयात् सिद्धत्वं नाम। सूत्रे तम् आश्रित्य कार्यविधानात् सः सिद्धः इति स्वीकर्तव्यम्। तर्हि अतोरोरप्लुतादप्लुते इत्यत्र
रुम् आश्रित्य रोह इति रुम् आश्रित्य उकाररूपकार्यविधानाज्ञापकात् सः रुः सिद्धः इति अङ्गीक्रियते। एवमेव प्रकृतेऽपि ईत्वम् ऊत्वञ्च मीत्वं मूत्वञ्च निमित्तीकृत्य प्रगृह्य संज्ञा विधीयते अदसोमादिति सूत्रेण इति कृत्वा किं स्वीक्रियते? मीत्वं मूत्वञ्च सिद्धं भवति इति स्वीक्रियते। तस्मात् आश्रयात् सिद्धत्वमस्ति, असिद्धत्वं नास्ति। असिद्धत्वाभावात् विप्रतिषेधः वक्तुं शक्यते। असिद्धत्वं नास्ति इत्युक्ते सिद्धत्वं वर्तते। सिद्धत्वमस्ति चेत् विप्रतिषेधः आयाति। विप्रतिषेधे परमित्यनेन प्रगृह्यसंज्ञा भवति। अतः एचोयवायावः इति न प्रवर्तते। तस्मात् दोषः नास्ति इति प्रकृते समन्वयः। एतदुपरि एकः प्रश्नः उदेति, भवान् किमर्थम् अतोरोरप्लुतादप्लुते इत्यादि सूत्रं षष्ठे अध्याये पठति इति। किं करणीयं तर्हि? ससविशोरुः इत्यस्य अग्रे लिखतु भवान् सूत्रम्। अतोरोरप्लुतादप्लुते हसिच इत्यादि सूत्रं तस्य अग्रे लिखतु। तदानीम् असिद्धत्वं न भवति खलु इति तस्य प्रश्नः। अतः पश्यतु, अत्र वर्तते किन्न पुनः कारणं रोरत्वे आश्रयात् सिद्धो भवति न पुनर्यत्रैव रुः सिद्धः तत्रैव उत्वमुच्येत। किमर्थं भो भवान् आश्रयात् सिद्धत्वम् इत्यादि बहुकल्पनां करोति? किमर्थं भवता एवं सूत्रक्रमः न क्रियते इति तस्य प्रश्नः। षष्ठे अध्याये सूत्रं पठित्वा आश्रयात् सिद्धत्वं भवति इति एतावत् सर्वं चिन्तनापेक्षया अष्टमे अध्याये एव एतानि सूत्राणि पठतु। तेन असिद्धत्वं नास्ति, सिद्धत्वमेव भवति। तस्मात् कार्यं साधयितुं शक्यते खलु। अतः तत्रैव पठ्यताम् इति प्रश्नः। कुत्र पठनीयं? ससविशोरुः इत्यस्य अग्रे पठनीयम्। अतोरोरप्लुतादप्लुते हसिचा भो भगो अघो पूर्वस्य योषीव्यो लघुप्रयत्नतरश्चाकटायनस्य हलि सर्वं तत्रैव पठनीयम् इति आशयः। तथा कुर्मश्चेत् इतोपि लाघवमपि भवति। कथं लाघवम्? अतोरोरप्लुतादप्लुते इति एतावत् सूत्रं कर्तव्यं नास्ति। अतो अत उः इति सूत्रमलम्। अतोति उः इति सूत्रम्। अतोरोरप्लुतादप्लुते इति न, अतः अति उः इति सूत्रम्। रोः इत्यनुवर्तते, ससविशोरुः इत्यतः रुः इत्यनुवर्तते। अनन्तरम् अथवा रोस्सुपि इत्यस्माद्वा अत्र अनुवृत्तिर्भवति। रोस्सुपि इति तत्र वर्तते। ससविशोरुः इत्यस्य अग्रे क्रमे गम्यमाने रोसुपि इति किञ्चित् सूत्रमस्ति। तस्य अग्रे एतानि सूत्राणि पठ्यन्ते। ततः रोः इत्यनुवर्तते। अतः अत उरति इति सूत्रं क्रियते। अतोति उः इति वा अत उरति इति किमपि एकं सूत्रं क्रियते। अत्र कैयटः लिखति, पश्यतु। अनन्तरम् अत उरति इति वक्तव्यम्। तर्हि किं जातं? ससविशोरुः इत्यस्य अग्रे एतत् सूत्रं क्रियते इति कृत्वा रुः अस्य कृते सिद्धः भवति इति एकं प्रयोजनं। द्वितीयं किं प्रयोजनम्? एतत् सूत्रमिदानीं कुत्र वर्तते? त्रिपाद्यां वर्तते। अत उरति इति सूत्रम्। अस्य दृष्ट्या इदानीं प्लुतः सिद्धः अस्ति। प्लुतविधानम् एतस्य पूर्वमेव अस्ति। अतः प्लुतः अपि सिद्धः अस्ति। तर्हि प्लुतस्य व्यावृत्तिः अतः इति तपरकरणेनैव कर्तुं शक्या। अप्लुतादप्लुते इत्यपि पदं नापेक्षितं भवति इति बहुलाघवमस्ति। अतः भवान् एवम् आश्रयात् सिद्धं भवति इति एतावत् सर्वं कल्पनं किमर्थं करोति? रोरुत्वं कुत्र पठतु? ससविशोरुः इत्यस्य अग्रे एव पठतु इति प्रश्ने भाष्यकारः वदति, नैवं शक्यम्, एवं कर्तुं न शक्यते। किमर्थं न शक्यते? असिद्धे ह्याद्गुणा प्रसिद्धिः इति वार्तिकम्। असिद्धे यदि भवान् ससजुषोरुः इत्यस्य अनन्तरम् अतोरोरप्लुतादप्लुते इत्यनेन उत्वं करोति, तर्हि उत्वविधायकं सूत्रं कुत्र भवति? त्रिपाद्यां भवति।
तत्त्रिपादीस्थं सूत्रं सपादसप्ताध्यायीं प्रति असिद्धं भवति। सत्यं वा? तर्हि एकम् उदाहरणं स्वीकुर्मश्चेत् शिवोर्च्यः इति उदाहरणं कर्तव्यम् अस्माभिः। शिव रु अर्च्य इत्यवस्थायां रु इत्यस्य स्थाने किं सूत्रमिदानीम् अत उरति इति सूत्रम्। अतोरोरप्लुतादप्लुते इति न, अत उरति इति सूत्रेण किं क्रियते? रोः स्थाने उकारः क्रियते। किं जातं? शिव उ अर्च्य इति जातम्। इदानीं किं करणीयम्? शिव उ अकारस्य अग्रे यदा उकारो भवति तदा का सन्धिः कर्तव्या? आद्गुणः इत्यनेन गुणः कर्तव्यः। सत्यं वा? तदानीं गुणे कृते शिवो अर्च्य इति जातम्। इदानीं पुनः कः सन्धिः कर्तुं शक्यते? ओकार अकारयोर्मध्ये पूर्वरूपसन्धिः कर्तुं शक्यः। तर्हि पूर्वरूपसन्धिः क्रियते चेत् शिवो अर्च्यः इत्यवस्थायां शिवोर्च्यः इति रूपं सिद्ध्यति। तर्हि अतोरोरप्लुतादप्लुते इत्यनेन उत्वकरणानन्तरं कार्यद्वयमस्माभिः कृतम्। आद्गुणः इत्यनेन गुणः, अनन्तरम् एङः पदान्तादति इत्यनेन पूर्वरूपम्। तर्हि आद्गुणः एङः पदान्तादति इति सूत्रद्वयं कुत्र अस्ति? सपादसप्ताध्याय्याम् अस्ति। सत्यं वा? यदि अस्माभिः अतोरोरप्लुतादप्लुते इति सूत्रेण सपादसप्ताध्याय्यां वर्तमानेन उकारः क्रियते, तर्हि सः उकारः ज्ञायते इति कृत्वा ततः परं गुणः पूर्वरूपमित्यादिकं भवितुमर्हति। यदि अस्माभिः सूत्रं त्रिपाद्यां स्थापयित्वा अत उरति इति सूत्रं कृत्वा तेन उत्वं क्रियते, तर्हि सः उकारः एव एतेषां सूत्राणां दृष्ट्या असिद्धः अस्ति। उकारः असिद्धश्चेत् इमानि सूत्राणि किं चिन्तयन्ति? शिवरु अर्च्य इत्येव अस्ति इति चिन्तयन्ति। शिवरु अर्च्य इति वा शिवस् अर्च्य इति वा अस्ति इति चिन्तयन्ति। तर्हि उत्वम् अस्ति इति न ज्ञायते। न ज्ञायते चेत् गुणः अपि नास्ति, पूर्वरूपमपि नास्ति, शिवोर्च्यः इति रूपमेव न स्यात् इति दोषः। अतः तादृशदोषस्य वारणार्थं भाष्यकारः किं वदन्नस्ति? सूत्रकारेण एवं सूत्रः क्रमः कृतः इति वदन्नस्ति। पश्य, तत्र ग्रन्थे वर्तते नैवं शक्यं, यथा भवान् वदति तदा सूत्रक्रमः कर्तुं न शक्यते। किमर्थं न शक्यते? असिद्धे ह्युत्वे आद्गुणस्य अप्रसिद्धिः स्यात्। असिद्धे ह्युत्वे यदि भवान् अत उरति इति सूत्रं कृत्वा त्रिपाद्याम् उत्वसूत्रं स्थापयति, तर्हि तस्य त्रिपादीस्थस्य उत्वस्य असिद्धत्वात् आद्गुण अप्रसिद्धिः, अप्रसिद्धिः इत्युक्ते अनिष्पत्तिः, प्रवृत्त्यभावः स्यात्। कुत्र? वृक्षोत्र प्लक्षोत्र। वृक्षस् अत्र इत्यवस्थायां सशेषोरुः इति ऋत्वं, ततः परम् उत्वम् अतोरोरप्लुतादप्लुते, ततः परम् आद्गुणः, अनन्तरम् एङः पदान्तादति इति कुर्मश्चेत् वृक्षोत्र प्लक्षोत्र इति सिद्ध्यति। भवता तु उत्वं त्रिपाद्यां स्थाप्यते चेत् उत्वमसिद्धं, तदा गुणोऽपि न भवितुमर्हति, पूर्वरूपमपि न भवितुं शक्नोति। वृक्षोत्र प्लक्षोत्र तस्मात् तत्र आश्रयात् सिद्धत्वम् एषितव्यं। यथा तत्र आश्रयात् सिद्धत्वं भवति एवमिहाप्याश्रयात् सिद्धत्वं भविष्यति। अतः मया किं कर्तव्यं? त्रिपाद्यां नीत्वा सूत्रं स्थापयितुं न शक्यते। सपादसप्ताध्याय्यामेव अतोरोरप्लुतादप्लुते इति सूत्रं स्थापनीयं। तथा स्थापनं यदा कृतं तदानीम् आश्रयात् सिद्धत्वम् इत्येव पक्षः स्वीकरणीयः। तर्हि रोः अतोरोरप्लुतादिप्लुते इति सूत्रे रोः इति आश्रयणात् ससविषोरुः इत्यनेन क्रियमाणं ऋत्वं यथा सिद्धं भवति, असिद्धं न, यथा सिद्धं भवति तद्वत्
अदसोमादिति सूत्रे मकारादग्रे वर्तमानयोः ईकार ऊकारयोः प्रगृह्य संज्ञा विधान सामर्थ्यात् आश्रयात् तत् अदसोसेर्दादुदोमः अथवा एत ईद् बहुवचने इति वा सूत्रेण क्रियमाणं मीत्वं मूत्वञ्च सिद्धं भविष्यति। अतः सिद्धं भवति चेत् विप्रतिषेधः भवति, विप्रतिषेधः आयाति चेत् विप्रतिषेधे परङ्कार्यमित्यनेन किं कर्तुं शक्यते? परत्वात् प्रगृह्य संज्ञा, अतः अयादयः न भवन्ति इति वक्तुं शक्यते इति विप्रतिषेधाद्वा इति वार्तिककारस्य उत्तरं सम्यगस्ति इति स्थापनं कृतम्। इति सः विचारः समाप्तः। इदानीम् उत्तरान्तरं वक्ष्यति भाष्यकारः। एतदुत्तरं वार्तिककारस्य नास्ति, अथवा इति उत्तरान्तरं वक्ष्यति। अथवा प्रगृह्य संज्ञा वचनसामर्थ्यादयादयो न भविष्यन्ति इति। प्रगृह्य संज्ञा वचनसामर्थ्यात् तर्हि यथा एतत् कुत्र उक्तं? भाष्यकारेण पूर्वमेव उक्तं, वचनार्थो हि सिद्धे इति वार्तिके उक्तं। तर्हि तदेव पुनः अत्र वदन्नस्ति, तावदेव। नूतनं किमपि न उच्यमानं, यत् पूर्वमुक्तं तदेव स्मर्यमाणं, तावदेव। प्रगृह्य संज्ञा वचनसामर्थ्यादयादयो न भविष्यन्ति। प्रगृह्य संज्ञायाः केवलम् अनुनासिकनिवारणं प्रयोजनं चेत् इति वदामश्चेत् तदानीं तु न हि एकं प्रयोजनं योगारम्भं प्रयोजयति, तस्मात् बहूनि प्रयोजनानि वक्तव्यानि। प्रगृह्य संज्ञा विधानसामर्थ्यात् अयादयः न भवन्ति इत्यपि उत्तरम्। ततः परम् अथवा इदानीं पुनरेकं विशिष्टम् उत्तरं वक्तुम् आरम्भं करोति। किं तदुत्तरं? योगविभागः करिष्यते। अत्र सूत्राणां क्रमव्यत्ययं कृत्वा लघुना उपायेन अर्थसिद्धिः साध्यते इति भाष्यकारस्य आशयः। किं करोति इदानीम्? अदसोमात् अनन्तरम् इदूदे द्विवचनं प्रगृह्यम् इति सूत्रद्वयं योजयित्वा किमपि विशिष्टं करोति, येन कोऽपि दोषः एव न भवति। किं करोति? ईदूदे द्विवचनं प्रगृह्यम् अदसोमात् इति सूत्रक्रमः वर्तते पाणिनीयः, तदादौ निष्कासयति। तत् किं करोति? अदसः इति प्रथमं सूत्रं करोति। अदसः अर्थात् पूर्वं वर्तते ईदूदे द्विवचनं प्रगृह्यम्, तस्य अग्रिमं सूत्रं किम्? अदसः इति सूत्रम्। कः अर्थः अदसः इति सूत्रस्य? अदशब्दस्य ईदादयः प्रगृह्य संज्ञा भवन्ति इत्यर्थः। अदशब्दस्य मकारस्य अपेक्षा नास्ति, मकारस्य अग्रे ईदूत् भवेताम् इति नियमः नास्ति। किं भवेत्? ईकारः ऊकारः भवेत्। तत्र मकारः अस्ति वा नास्ति वा न चिन्त्यते। तर्हि अदसः ईदादयः प्रगृह्य संज्ञा भवन्ति इत्युच्यते। ततः परं किं क्रियते? मात् इति अग्रिमं सूत्रम्। एतत् सूत्रं किमर्थं? मात् परे ईदादयः प्रगृह्य संज्ञा भवन्ति अदसः इत्येव इति सूत्रार्थः। अदसः मात्पराः ईदादयः प्रगृह्य संज्ञाः भवन्ति। अयि भोः, इदानीम् अदसः ईदादयः प्रगृह्य संज्ञा भवन्ति इति पूर्वसूत्रेण उक्तम्, अदसः इति सूत्रेण। अग्रे मात् इति सूत्रेण किमुच्यमानम्? अदसः मकारात् पराः ईदादयः प्रगृह्य संज्ञा भवन्ति इति। अरे, किम् अधिकमुक्तं भवता? उभयं समानमेव खलु वदति। अदसः ईदादयः प्रगृह्य संज्ञाः भवन्ति, अदसः मकारात् पराः ईदादयः प्रगृह्य संज्ञाः भवन्ति। किं विशेषः? किमर्थमयं योगविभागः कृतः? किमपि विशिष्टं प्रयोजनं नैव कृतं खलु भवता। तदानीं किमर्थो योगविभागः इति अत एव प्रश्नः। किमर्थः अयं योगविभागः? एको यत्तत्सिद्धे प्रगृह्यकार्यं तदर्थः अपरः यदसिद्धे इति वदति। पश्यतु, इदानीं स्पष्टं कृतं भाष्यकारेण। अत्र मया किमर्थं योगविभागः कृतः इत्युक्ते विशेषकार्यार्थं योगविभागः कृतः।
कः सः विशेषकार्यरूपः इत्युक्ते अत्र एकः अदसः इति प्रथमः योगः। अदसः इति सूत्रं किमर्थं? यत्र प्ररिह्यसंज्ञा सिद्धा तत् कार्यार्थं। तत् किं कार्यम्? अनुनासिकव्यावृत्तिः इति तस्य कार्यम्। अदसः एकः यत्तत् सिद्धे प्ररिह्यकार्यं तदर्थः। तर्हि अदसः इति अयं योगः किं कार्यार्थः? अणो प्ररिह्यस्य अनुनासिकः इत्यनेन विधीयमान अनुनासिकनिषेधार्थः। तर्हि अदसः इति सूत्रस्य तत् प्रयोजनं किं प्रयोजनम्? अणोप्ररह्यस्य अनुनासिकः इत्यत्र अनुनासिकनिषेधः प्रयोजनं। द्वितीयं सूत्रं किं? मात्। माद् इति सूत्रस्य किं प्रयोजनम्? एचोयवायावः न भवन्ति प्रकृतिभावो भवति इति कथनं प्रयोजनं। तर्हि अदसोमादिति एकस्मिन् सूत्रे कर्तव्ये योगविभागः यः कृतः सः कञ्चित् विशेषमर्थं गमयति, अत्र असिद्धत्वं न भवति इति। अतः अदसः इति सूत्रेण किं क्रियते? अणोप्ररह्यस्यानुनासिकः इत्यत्र कार्यं क्रियते। मादिति सूत्रेण किं क्रियते? एचोयवायावः इत्यादीनां व्यावृत्तिः क्रियते इति योगविभागेनापि अत्र दोषः वारयितुं शक्यः इति भाष्यकारेण उत्तरान्तरं दत्तम्। किमस्ति? अथवा योगविभागः करिष्यते अदसः ईदादयः प्ररिह्यसंज्ञा भवन्ति इति। अदसः इति प्रथमो योगः, तस्य अयमर्थः। ततः मात् इति सूत्रं, तस्य कः अर्थः? माच्च परे ईदादयः प्ररिह्यसंज्ञा भवन्ति इति। कस्य भोः? मकारादग्रे वर्तमानानाम् ईदादीनां प्ररिह्यसंज्ञा भवति। कस्य? सर्वस्य भवति वा? इदानीं रामशब्दे अस्ति अथवा रामू इति कश्चन अस्ति इति चिन्त्यतां, रामू इति द्विवचनं भवति, तत्रापि भवति वा? न न, अदस इत्येव। अदसित्यनुवर्तते, अदस इत्येव। किमर्थो भवो सर्वत्र समानः अर्थः उच्यते चेत् किमर्थं योगविभागः? एकः यत् सिद्धे प्ररिह्यकार्यं तदर्थः, अपरः यदसिद्धे। तर्हि असिद्धेषु कार्येषु कार्यार्थं मादिति योगः, सिद्धेषु अणोप्ररह्यस्य इत्यादिषु कार्यार्थम् अदसः इति योगः। तस्मात् इष्टसिद्धिर्भवति इति प्रश्ने भोः एवं कर्तुं न शक्यते, एवमपि दोषो भवति। भवान् एवं योगविभागं करोति चेत् पुनर्दोषो भवति। कः दोषः? अतिव्याप्तिरूपदोषः। दोषः त्रिविधः भवति: अव्याप्तिः, अतिव्याप्तिः, असंभवः इति त्रिविधः दोषः भवति। अव्याप्तिः इत्युक्ते यद्रूपं साधनीयं तदपि रूपं न साध्यते चेत् अव्याप्तिः। अतिव्याप्तिः इत्युक्ते यद्रूपं न साधनीयं तदपि साध्यते चेत् अतिव्याप्तिः। यत्र नापेक्षितं तत्रापि सूत्रं कार्यं करोति चेत् अतिव्याप्तिः, यत्र अपेक्षितं तत्रापि न करोति चेत् अव्याप्तिः। असंभवः इत्युक्ते एतादृशरूपमेव नास्ति चेत् असंभवः। तर्हि अत्र कीदृशः दोषः? अतिव्याप्तिरूपः दोषः। कुत्र? अमुया अमुयोः इत्यत्र दोषः इति पुनराशङ्का वर्तते। तं ग्रन्थम् अग्रिम अवधौ वयं पश्यामः।